येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सूत्र संख्या 1783। अस्माकं भावकर्म प्रकरणं चलति। भावकर्म प्रकरणे तत्र अग्रिमं सूत्रं न नञ् पूर्वात् तत्पुरुषात् अचतुर अचतुर संगत लवण वट युद्ध कत रस लसेभ्यः इति अग्रिमं सूत्रं। न नञ् पूर्वात् पुरुषात् तत्पुरुषात् अचतुर संगत लवण वट युथ कत रस लसेभ्यः इति तत्र चतुर संगत लवण वट युथक युथक वा सत्यं युथ युथ कतर युथ कत रस युथ कत रस लस एतेभ्यः इत्यर्थे तत्र एष एतत् एषः शब्दः न नञ् पूर्वात् तत्पुरुषात् अचतुरसङ्गतलवणवटकतरसलसीभ्यः इति चतुष्पदं सूत्रम्। चतुष्पदं सूत्रमेतत् अचतुरसङ्गतलवणवटयुथकतरसलसेभ्यः इति किञ्चित् दीर्घं सूत्रम्। तत्र तस्य भावस्त्वतलौ इति अत्र अनुवर्तते। तद्धिताः ज्ञा प्रातिपदिकादित्यादि अत्र अधिकारः भवति। तत्र सूत्रार्थः तु एवमस्ति, भवन्तः तत्र द्रष्टुं शक्नुवन्ति। इतः परमिति त्वतल् विधेः ऊर्ध्वम् इत्यर्थः। इतः परम् इति अस्ति तत्र, इतः परम् इति सूत्रार्थे अस्ति। इतः परं ये भावप्रत्ययाः, इतः परम् इत्युक्ते इदानीं प्रत्ययद्वयम् अत्र विहितं, त्वा अनन्तरं तल्, इत ऊर्ध्वम् एतदनन्तरम् इत्यर्थः। एतयोः द्वयोः प्रत्ययोः विधेः अनन्तरम् अग्रे इत्यर्थः। इतः परं ये भावप्रत्ययाः, अन्यभावः ष्यङ् अस्ति, एतदस्ति, अण् अस्ति, भिन्नभिन्नभिन्नभावप्रत्ययाः इतोपि अग्रे विहिताः भवेयुः, तर्हि ते सर्वे भावप्रत्ययाः ते नञ् तत्पुरुषात् न स्युः। ते भावप्रत्ययाः नञ् तत्पुरुषात् न भवति। यत्र तत्पुरुषसमासः नञ् तत्पुरुषः भवति, तस्मात् इतः परं ये प्रत्ययाः भवन्ति ते प्रत्ययाः न भवन्ति इत्यर्थः। परन्तु तत्रापि किञ्चित् एवं व्यावृत्तिः अस्ति, किं चतुरादीन् शब्दान् विहाय, अर्थात् ते शब्दाः नञ् तत्पुरुषे भवन्ति चेदपि तत्र अन्ये प्रत्ययाः भवन्ति। ते शब्दाः नञ् तत्पुरुषे भवति चेदपि किं भवति, तत्र तु अन्ये प्रत्ययाः भवन्ति। के प्रत्ययाः भवन्ति? त्वतलौ इति इतः परं ये भावप्रत्ययाः ते नञ् तत्पुरुषात् न स्युः। अचतुरादीन् वर्जयित्वा, तर्हि तत्र यदा उदाहरणम् अचतुर इति शब्दः, अचतुर, असङ्गत, अलवण, अकट इति एवं शब्दाः भवन्ति। तेभ्यः शब्देभ्यः
तेभ्यः शब्देभ्यः इतः परं ये बहवः प्रत्ययाः भवन्ति ते भवन्ति तान् विहाय अन्यनन्यतत्पुरुष शब्देभ्यः इतः परं ये भावप्रत्ययाः विधीयन्ते ते भावप्रत्ययाः न भवेयुः इति अत्र एकया दृष्ट्या तद् विधिनिषेधः विधिनिषेधः अस्ति तत्र तदनुसार सूत्रार्थः स्पष्टः तावदेव अस्ति दीर्घं सूत्रमस्ति चेदपि अर्थः तु अत्यन्तः सरलः अर्थः नञ्पूर्वात् इत्युत्तरस्य प्रतिषेधः इति भाष्यादिति भावः प्रतिषेधसूत्रमस्ति चतुरादीनि चतुर सङ्कत लवण वट बुध कत रस लस एतान् वर्जयित्वा इत्यर्थः अन्यत्र न भवति यदा पश्यतु तत्र उदाहरणं पश्यामः कथं तत्र एतत् न भवति इत्यस्य उदाहरणं पश्यामः यदा अपतित्वम् इति तत्र उदाहरणं दत्तम् अपतित्वम् अपतेः भावः जिसको स्वामी नहीं है यस्य स्वामी नास्ति तस्य स्वभावः इत्यर्थे अपतित्वम् इति शब्दः यः स्वामी नास्ति स्वामी नास्ति यस्य स्वामी नास्ति यः स्वामी नास्ति तस्य स्वभावः अपतेः भावः इत्यर्थे वस्तुतः तत्र यक् प्रत्ययः भवितुम् अर्हति पत्यन्त पुरोहतादिभ्यो यक् इति सूत्रमस्ति पत्यन्त पति यस्य शब्दस्य अन्ते भवति तस्मात् पत्यन्त पुरोहितादिभ्यो यक् इति अग्रे भवति तत् सूत्रम् इदानीं वयं मनोरमायां पश्यामः मनोरमायामस्ति इह पत्यन्त पुरोहिताभ्यः इति यक् वस्तुतः भवितुम् अर्हति परन्तु तत्र नञ्जतत्पुरुषात् न भवति इति उक्तम् अपति इति शब्दः नञ्जतत्पुरुषः तेन कारणेन तत्र अयम् अपवादप्रत्ययः तु न भवति अयम् अपवादप्रत्ययः सामान्यप्रत्ययः तु पूर्वमुक्तं तर्हि पत्यन्तपुरोहितादिभ्यः इति यक् प्रत्ययः विधीयते सः प्रत्ययः अत्र नञ्जतत्पुरुषत्वात् अनेन सूत्रेण अत्र न भवति इत्यर्थः तेन त्वप्रत्ययः भूत्वा अपतित्वम् इति रूपं भवति अपतित्वम् इति रूपं भवति तदेकम् उदाहरणं तत्र यक् प्रत्ययः न भवति अपतित्वम् इति रूपम् अपरमपि अस्ति अपटोः भावः पटु अपटु न तत्पुरुषः अपटोः भावः नै तत्पुरुषः अपटोः भावः इत्यर्थे तत्र अण्प्रत्ययः भवितुमर्हति इगन्दाच्च लघुपूर्वात् इति एकं सूत्रमस्ति इगन्दाच्च लघुपूर्वात् इति भवितुमर्हति इगन्दाच्च लघुपूर्वात् इति 511-128 तेन सूत्रेण तत्र अण्प्रत्ययः भवितुमर्हति परन्तु अत्र नञ्पूर्वकत्वमस्ति एतस्य नञ्पूर्वतत्पुरुषः अस्ति नञ्तत्पुरुषः अस्ति इति कृत्वा तस्य अण्प्रत्ययस्य अत्र प्रतिषेधः तेन अत्रापि सामान्यम् औत्सर्गिकं त्वप्रत्ययः भूत्वा तत्र किं रूपं भवति अपटुत्वम् इति रूपं भवति अपटुत्वम् अपटुत्व अपटुत्व सुप्रत्ययमादेशे पूर्वरूपे अपटुत्वम् इति अत्र अण्प्रत्ययस्य प्रतिषेधः भवति अण्प्रत्ययस्य प्रतिषेधः भवति अपतित्वम् अपटुत्वम् इति नञ्पूर्वात् इति किमर्थम् उक्तम् अन्यत्र तु भवत्येव यत्र नैतत्पुरुषः न भवति तत्र तु भवत्येव अयं प्रत्ययः तत्र तु भवितुम् अर्हति तद्दर्शयितुं नैतत्पुरुषव्यावृत्तिनिमित्तं सूत्रे नन्तत्पुरुषः इति तर्हि तस्य एकं प्रत्युदाहरणं पश्यतु बृहस्पति बृहस्पतेः भावः पश्यतु तत्र पत्यन्तशब्दः पत्यन्तशब्दः बृहस्पतेः भावः
बार्हस्पत्यम् बार्हस्पत्यमिति तत्र तु यक् प्रत्ययः भवति पत्यन्तपुरोहितादिभ्यः इति तत्र नैतत्पुरुषः नास्ति नैतत्पुरुषः नास्ति इति कृत्वा तत्र च अपवादप्रत्ययः भवति तर्हि पत्यन्तपुरोहितादिभ्यः इति सूत्रेण बृहस्पतिशब्दात् यः प्रत्ययः भवति आदिवृद्धिः भवति इति च बृहस्पति बृहस्पति भवति यः प्रत्ययः भवति कारस्य लोपः भवति तर्हि बार्हस्पत्य बार्हस्पत्य इति तत्र प्रातिपदिकं भवति तस्मात् सुप्रत्ययमादेशे बार्हस्पत्यम् इति उक्तम् बार्हस्पत्यमिति एकम् उदाहरणं दत्तं तदनन्तरं पुनः तत्पुरुषाद् किम् इति अस्ति तत्पुरुषाद् इति किमर्थं नहि तत्पुरुषाद् इति तत्पुरुषस्य ग्रहणं कृतं किमर्थं यत्र तथा नास्ति तत्पुरुषः नास्ति नन्यस्ति परन्तु तत्पुरुषः नास्ति तर्हि तत्र तु अयं प्रतिषेधः नास्ति इति दर्शयितुं यत्र तत्पुरुषः अस्ति नन्यस्ति तत्पुरुषः नास्ति तर्हि तत्र अयं प्रतिषेधः नास्ति यदा उदाहरणं प्रत्युदाहरणं न अस्य पटवः सन्ति इति अपटुः तत्र पश्यतु अपटुः इति शब्दः अस्ति अपटुः इति यः शब्दः अस्ति सः शब्दः नञ् अस्ति चेदपि तत्पुरुषः नास्ति अयं शब्दः बहुव्रीहिः अस्ति न अस्य पटवः सन्ति इति अपटुः इति तस्य भावः अपाटवम् इति भवति तत्र अपटुत्वं न भवति किमर्थं तत्र नञ् तत्पुरुषः नास्ति तत्पुरुषः नास्ति अयं तेन कारणेन तत्र अण्प्रत्ययः भवति अण्प्रत्ययः भवति केन सूत्रेण अण्प्रत्ययः भवति तत्र एकम् अपवादसूत्रमस्ति तद्वयं पूर्वम् उक्तवन्तः तेन सूत्रेण इगन्ताच्च लघुपदात् इगन्ताच्च लघुपद लघुपूर्वात् इति इगन्ताच्च लघुपूर्वात् इति सूत्रेण अपटुशब्दात् अण्प्रत्ययः भवति तत्र अण्प्रतिषेधः नास्ति कारणं तत्र तत्पुरुषसमासः नास्ति इत्यर्थः अपटु आ अपटु आ इति दीर्घः भवति आदिवृद्धि आपटु आ ओर्गुणः आपटु आ अवादेशे आपटव इति प्रातिपदिकं भवति सुप्रत्ययमादेशे पूर्वरूपे आपटम् अचतुर इत्यादि किमर्थम् इति अचतुर इत्यादि शब्दे शब्दानाम् उल्लेखः अत्र किमर्थम् अत्र नियमः अस्ति एते शब्दाः नञ् तत्पुरुषे भवन्ति चेदपि तत्र तु अयं प्रतिषेधः नास्ति इत्यर्थः चतुर इत्यादि शब्दाः नहि तत्पुरुषे भवति तथापि अयं प्रतिषेधः तत्र न भवति प्रतिषेधः नास्ति तद्दर्शयितुं तत्र एते शब्दाः उक्ताः तस्य उदाहरणानि अपि दत्तानि सन्ति अचातुर्यम् असाङ्गत्यम् आचातुर्यम् आसङ्गत्यम् आलवण्यम् आवट्यम् आयुध्यम् आकत्यम् आरस्यम् आलस्यम् इति एतानि तत्र उदाहरणानि तत्र दत्तानि सन्ति तत्र आच आच आचतुर्यम् इति अचतुर इति शब्दः अचतुरस्य भावः इत्यर्थे तत्र सर्वत्र श्यङ् प्रत्ययः भवति ब्राह्मणादित्वा श्यञ् इति तत्र उक्तमस्ति गणपठितशब्दः तेन तदग्रे सूत्रं भवति गणपठितशब्दः अस्ति तत्र श्यङ् प्रत्ययः भवति श्यङ् प्रत्ययः भवति तेन किं भवति
शङ्गप्रत्ययः भवति चेत् अचतुर शङ् दीर्घः आदिवृद्धि आचतुर य यस्य इति चेत् अकारलोपः आचतुर य आचतुरि आचतुर्य इति रूपं भवति सर्वं तादृशमेव अस्ति असङ्गतस्य स्वभावः असङ्गतस्य भावः असाङ्ग आसङ्गत्यम् आसङ्गत्यं सङ्गतं नास्ति असङ्गतमिति सङ्गतं न न सङ्गतम् असङ्गतम् इत्यर्थे तस्य भावः इत्यर्थे आसङ्गत्यम् न लवणम् अलवणम् अलवणस्य भावः आलवण्यम् अलवणस्य भावः आलवण्यम् इति शङ् सर्वत्र शङ् प्रत्ययः पुनः किमस्ति वटभिन्नम् इति न वटः इति अवटः अवटु अवट अवट इति शब्दः न वट अवट अवटस्य स्वभावः आवट्यम् आयुधस्य भावः आयुध्यं न युधः यः युद्धं कर्तुं कोलाहलं करोति युद्धं कलहं न करोति इति यः न युधः अयुधः तस्य भावः आयुध्यम् आकत्यम् एकः वृक्षः अस्ति न कत अकत कश्चन वृक्षविशेषः अस्ति अकथमिति अकतशब्दात् शन्यम् यः वृक्षः कतः नास्ति न कतः अकतः तस्य भावः आकत्यम् आरस्यम् इति अग्रिमः शब्दः रसः आरस्यम् अरसस्य भावः न रसः अरसः अरसस्य भावः आरस्यम् न लसः अलसः अलसस्य भावः आलस्यम् तद् वयं सर्वे जानीमः अस्माकं प्रसिद्धमस्ति आलस्यं तु भवति ममापि भवति मध्ये मध्ये एवम् एते शब्दाः निष्पन्नाः अत्र एतेषु सर्वेषु शब्देषु किं न भवति सः प्रतिषेधः न भवति नञ्पूर्वतत्पुरुषात् न इति प्रति इतः परं नञ्पूर्वतत्पुरुषात् इति यः प्रतिषेधः उक्तः प्रत्ययः न इति सः प्रतिषेधः एतेषु शब्देषु न भवति इति प्रत्युदाहरणरूपेण एते शब्दाः दर्शिताः प्रत्वादिभ्यः इमनि च वा इति अग्रिमं सूत्रम् प्रत्वादिभ्यः इमनि च वा प्रध्वादिगणः प्रध्वादिगणः प्रध्वादिगणे प्रधु मृदु महत् पटु तनु लघु बहु साधु आशु उरु गुरु बहुळ खण्ड दण्ड चण्ड अकिञ्चन बाल होड पाक वत्स मन्द स्वादु ह्रस्व दीर्घ प्रिय वृष ऋजु क्षिप्र क्षुद्र अणु एते शब्दाः पृथ्व्यादिगणे शब्दाः भवन्ति एतेभ्यः शब्देभ्यः इमनिच् वा इति इमनिच् इति प्रत्ययः इमनिच् इति प्रत्ययः इमनिच् इति प्रत्ययः
तस्य भावः इति अनुवर्तते, तस्य भावस्त्वतर इति अनुवर्तते, तच्छिदाः इत्यादि तत्र एवं भवति। तत्र एकं विवरणमस्ति प्रकृतसूत्रे वाग्रहणं किमर्थम् इति एक विषये किञ्चित् वदति। पृथिव्यादिभ्यः पृथ्वादिभ्यः इमनि च्वा इति वाग्रहणं तत्र किमर्थं कृतं, कारण तत्र वाग्रहणस्य आवश्यकता नास्ति एव। एते प्रत्ययाः वैकल्पिकाः इति वयं समर्थानां प्रथमाद् वा इति तत्र आरम्भे एव उक्तवन्तः। अत्र तु वा इत्यस्य आवश्यकता वस्तुतः नास्ति, समर्थानां प्रथमाद् वा इति महाविभाषा इति वदति। तत् यदा महाविभाषा अस्ति, सा पूर्वम् उक्तमस्ति, महाविभाषा अस्ति, तस्य अधिकारेणैव तत्र पाक्षिकम् औचित्यं तु सिद्धमस्ति। तर्हि पुनः इमनिचिति सः किमर्थमिति एतदर्थम् उक्तमस्ति, वाग्रहणेन अन्येषामपि प्रत्ययानां तत्र योगः भवति। अर्थात् इमनिच् प्रत्ययः अपि भवितुम् अर्हति, अथवा किं भवति त्वा तल् इत्यादि प्रत्ययाः अपि तत्र भवितुम् अर्हन्ति इति, तदर्थं वाग्रहणं कृतम्। अर्थात् वावचनम् अनादिसमावेशार्थम् इति उक्तम्। अत्र वाग्रहणं वा इति ग्रहणं, वा इति तत्र सूत्रे ग्रहणमस्ति, तदन्येषां शब्दानाम् अथवा यदा तत्र इगन्ताच्च लघुपूर्वादिति सूत्रेण अण् प्रत्ययः भवति, तत्र चण्डघण्टादिषु गुणवचनलक्षणशन्यप्रत्ययः भवति, एवं बालवत्सादिषु वयोवचनलक्षणस्य अञश्च औत्सर्गिकस्य समावेशार्थम् इत्यर्थः। इत्युक्ते तद् सरलरूपेण अणादि अन्यप्रत्ययानामपि समावेशार्थं किमस्ति सूत्रे वा शब्दस्य ग्रहणम् इति। मनोरमायां पश्यतु तत्र पृथु मृदु प्रभृतिषु इकन्तात् च लघुपूर्वात् इत्यान् तद्भवितुमर्हति। चण्डघण्टादिषु गुणवचनलक्षणशन्यः, बालवत्सादिषु वयोवचनलक्षणस्य अन्यश्च औत्सर्गिकस्य समावेशार्थमितम्। अन्यथा किं भवति, अन्यथा महाविभाषा वशात् अपवादेन मुक्ते पुनरुत्सर्गः न प्रवर्तते इति, तेन तत्र अन्येषां सूत्राणां प्रवृत्ति तत्र भवितुं न अर्हति इति कृत्वा अत्र वा ग्रहणं कुर्मः। तस्य उदाहरणं तु अग्रिमसूत्रानन्तरं भवति। तत्र प्रसङ्गवशात् षष्ठाध्यायस्य सूत्रद्वयम् अत्र विव्रियते, तदनन्तरं पुनः प्रकृतमनुसरामः। एतस्य उदाहरणानि एतयोः द्वयोः सूत्रविवरणानन्तरं भवति। तर्हि तत्र षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं तत्र 161 प्रथमं सूत्रमिति, अत्र द्वयोर्मध्ये प्रथमं सूत्रमिति आशयः। र ऋतो हलादेर्लघोः इति, र ऋतो हलादेर्लघोः इति सूत्रम्। र ऋतः, रः ऋतः, हलादेः लघोः इति पदच्छेदः। रः ऋतः हलादेः लघोः इति पदच्छेदः। हलादेः लघोः ऋकारस्य रहस्यात् इष्ठेमेयस्सु इति, इष्ठेमेयस्सु इति तदनुवृत्ति अस्ति, इष्ठेमेयस्सु इति अनुवृत्ति अस्ति। तुरिष्ठेमेयस्सु इति एकं सूत्रमस्ति, तुरिष्ठेमेयस्सु इति सूत्रमस्ति, तस्मात् सूत्रात् इष्ठेमेयस्सु इति अनुवर्तते। तद् वस्तुतः इष्ठेमेयस्सु इति त्रयाणां प्रत्ययानां समाहारः, इष्टन् इमनिच्च इयसु, इष्टन् इमनिच् इयसुन् इति एतेषु प्रत्ययेषु परेषु इत्यर्थः। इष्टमेयेषु इत्युक्ते, इष्टेमेयेषु इत्युक्ते इष्टन् इमनिच्च
इयसु एतेषु प्रत्ययेषु परेषु हलादेः लघोः ऋकारस्य हलादि हल्वर्णः आरम्भे भवति तदनन्तरं लघोः ऋकारस्य ह्रस्व ऋकारस्य लघोः ऋकारस्य इति हलादि अनन्तरं ह्रस्व ऋकारः तस्य रः स्यात् रेफा आदेशः स्यात् इत्यर्थः रेफः आदेशः स्यात् हलादेः लघोः ऋकारस्य हलादि ह्रस्व ऋकारस्य स्थाने रेफः आदेशः भवति कत् किं परे इष्टन् इमनिच् इयसुन् एतेषु प्रत्ययेषु परेषु इत्यर्थः हलादि लघोः ऋकारस्य रहस्यात् इष्ठे मेयसु इति उक्तं तदुक्त्वा सूत्रार्थः स्पष्टः तदनन्तरं टेः इति सूत्रं टेः इति सूत्रं वस्तुतः बहुवारम् अस्माभिः पठितवन्तः भिन्न टेः इति द्वित्रिस्थानेषु सूत्राणि सन्ति टेः इति सूत्रं तु भिन्नभिन्न टेः इति अहं पश्यामि अष्टाध्याय्यां कदाचित् द्वयं वा त्रयं सूत्रमस्ति इति मन्ये टेः त्रिवारमस्ति इति मन्ये टेः इति बस्य टेर्लोपः स्यात् इष्टे मेयस्सु एवमेव एतेषु प्रत्ययेषु परेषु केषु केषु इष्टन् इमनिच्च अनन्तरं किमस्ति इयसु प्रत्ययेषु परेषु भस्य अङ्गस्य टेः टि इत्यस्य लोपः स्यात् इत्यर्थः टि लोपः भवति इत्यर्थः सूत्रार्थः स्पष्टः टि लोपविधायकं सूत्रम् इष्टमेयस्सु इदानीं तस्य उदाहरणानि तत्र दत्तानि पूर्वोक्त प्रध्वादिभ्यः इमनिच् वा इति तदा उक्तं तस्य उदाहरणं पृथोः भावः इति पृथोः भावः इत्यर्थे पृथु इति विशालता पृथु इति